अथ 43 सर्गः। ततः सन्दिश्य सुग्रीवः श्वशुरम् पश्चिमान् दिशम् वीरम् शतबलिम् नाम वानरम् वानरेश्वरः। उवाच राजा सर्वज्ञः सर्ववानरसत्तमः वाक्यमात्महितम् चैव रामस्य च हितम् तदा वृतः शतसहस्रेण त्वद्विधानाम् वनौकसा वैवस्वतसुतैः सार्धम् प्रविष्टः सर्वमन्त्रिभिः दिशम् ह्युदीचीम् विक्रान्तहिमशैलावतंसिकाम् सर्वतः परिमार्गध्वम् रामपत्नीम् यशस्विनीम् अस्मिन् कार्ये विनिर्वृत्ते कृते दाशरथेः प्रिये ऋणान्मुक्ता भविष्यामः कृतार्थार्थविदाम्बराः कृतम् हि प्रियमस्माकम् राघवेण महात्मना तस्य चेत्प्रतिकारोऽस्ति सफलम् जीवितम् भवेत् अर्थिनः कार्यनिर्वृत्तिमकर्तुरपि यश्चरेत् तस्य स्यात् सफलम् जन्म किम् पुनः पूर्वकारिणः एताम् बुद्धिम् समास्थाय दृश्यते जानकी यथा तथा भवद्भिः कर्तव्यमस्मत्प्रियहितैषिभिः अयम् हि सर्वभूतानाम् मान्यस्तु नरसत्तमः अस्मासु च गतः प्रीतिम् रामः परपुरञ्जयः इमानि बहुदुर्गाणि नद्यः शैलान्तराणि च भवन्तः परिमार्गम् तु बुद्धिविक्रमसम्पदा तत्र म्लेच्छान् पुलिन्दांश्च शूरसेनांस्तथैव च प्रस्थलान् भरतांश्चैव कुरूंश्च सह मद्रकैः काम्बोजयवनांश्चैव शकानाम् पत्तनानि च अन्वीक्ष्य दरदांश्चैव हिमवन्तम् विचिन्वथ लोध्रपद्मकखण्डेषु देवदारुवनेषु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः ततः सोमाश्रमम् गत्वा देवगन्धर्वसेवितम् कालम् नाम महासानुम् पर्वतम् तम् गमिष्यथ महत्सुतस्य शैलेषु पर्वतेषु गुहासु च विचिन्वत महाभागाम् रामपत्नीमनिन्दिता तमतिक्रम्य शैलेन्द्रम् हेमगर्भम् महागिरिम् ततः सुदर्शनम् नाम पर्वतम् गन्तुमर्हथ ततो देवसखो नाम पर्वतः पतगालयः नानापक्ष्यसमाकीर्णो विविधद्रुमभूषितः तस्य काननखण्डेषु निर्झरेषु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः तमतिक्रम्य चाकाशम् सर्वतः शतयोजनम् अपर्वतनदीवृक्षम् सर्वसत्त्वविवर्जितम् तत्तु शीघ्रमतिक्रम्य कान्तारम् रोमहर्षणम् कैलासम् पाण्डुरम् प्राप्य हृष्टा यूयम् भविष्यथ तत्र पाण्डुरमेघाभम् जाम्बूनदपरिष्कृतम् कुबेरभवनम् रम्यम् निर्मितम् विश्वकर्मणा विशालानलिनी यत्र प्रभूतकमलोत्पला हंसकारण्डवाकीर्णा अप्सरोगणसेविता तत्र वैश्रवणो राजा सर्वलोकनमस्कृतः धनदो रमते श्रीमान् गुह्यकैः सह यक्षराट् तस्य चन्द्रनिकाशेषु पर्वतेषु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः क्रौञ्चम् तु गिरिमासाद्य बिलम् तस्य सुदुर्गमम् अप्रमत्तैः प्रवेष्टव्यम् दुष्प्रवेशम् हि तत्स्मृतम् वसन्ति हि महात्मानस्तत्र सूर्यसमप्रभाः देवैरभ्यर्थिताः सम्यक् देवरूपा महर्षयः क्रौञ्चस्य तु गुहाश्चान्याः सानूनि शिखराणि च निर्दराश्च नितम्बाश्च विचेतव्यास्ततस्ततः अवृक्षम् कामशैलम् च मानसम् विहगालयम् न गतिस्तत्र भूतानाम् देवानाम् न च रक्षसाम् स च सर्वैर्विचेतव्यः ससानुप्रस्थभूधरः क्रौञ्चम् गिरिमतिक्रम्य मैनाको नाम पर्वतः मयस्य भवनम् तत्र दानवस्य स्वयम् कृतम् मैनाकस्तु विचेतव्यः ससानुप्रस्थकन्दरः स्त्रीणामश्वमुखीनाम् तु निकेतस्तत्र तत्र तु तम् देशम् समतिक्रम्य आश्रमम् सिद्धसेवितम् सिद्धा वैखानसा यत्र वालखिल्याश्च तापसाः
वन्दितव्यास्ततः सिद्धास्तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः हेमपुष्करसञ्छन्नम् तत्र वैखानसंसरः तरुणादित्यसङ्काशैर्हंसैर्विचरितम् शुभैः औपवाह्यः कुबेरस्य सार्वभौम इति स्मृतः गजः पर्येति तम् देशम् सदा सहकरेणुभिः तत्सरः समतिक्रम्य नष्टचन्द्रदिवाकरम् अनक्षत्रगणम् व्योम निष्पयोदमनादितम् गभस्तिभिरिवार्कस्य स तु देशः प्रकाश्यते विश्राम्यद्भ्यस्तपः सिद्धैर्देवकल्पैः स्वयम् प्रभैः तम् तु देशमतिक्रम्य शैलोदानाम निम्नगा उभयोस्तीरयोस्तस्याः कीचका नाम वेणवः तेन यन्ति परम् तीरम् सिद्धान् प्रत्यानयन्ति च उत्तराः कुरवस्तत्र कृतपुण्यप्रतिश्रयाः ततः काञ्चन पद्माभिः पद्मिनीभिः कृतोदकाः नीलवैदूर्यपत्राढ्या नद्यस्तत्र सहस्रशः रक्तोत्पलवनैश्चात्र मण्डिताश्च हिरण्मयैः तरुणादित्यसङ्काशा भान्ति तत्र जलाशयाः महार्हमणिपत्रैश्च काञ्चनप्रभकेसरैः नीलोत्पलवनैश्चित्रैः सदेशः सर्वतो वृतः निस्तुलाभिश्च मुक्ताभिर्मणिभिश्च महाधनैः उद्धूतपुलिनास्तत्र जातरूपैश्च निम्नगाः सर्वरत्नमयैश्चित्रैरवगाढानगोत्तमैः जातरूपमयैश्चापि हुताशनसमप्रभैः नित्यपुष्पफलास्तत्र नगाः पत्ररथाकुलाः दिव्यगन्धरसस्पर्शाः सर्वकामान् स्रवन्ति च नानाकाराणि वासांसि फलन्त्यन्येन गोत्तमाः मुक्ता वैदूर्यचित्राणि भूषणानि तथैव च स्त्रीणाम् यान्यनुरूपाणि पुरुषाणाम् तथैव च सर्वर्तुसुखसेव्यानि फलन्त्यन्येन गोत्तमाः महार्हमणिचित्राणि फलन्त्यन्येन गोत्तमाः शयनानि प्रसूयन्ते चित्रास्तरणवन्ति च मनःकान्तानि माल्यानि फलन्त्यत्रापरे द्रुमाः पानानि च महार्हाणि भक्ष्याणि विविधानि च स्त्रियश्च गुणसम्पन्ना रूपयौवनलक्षिताः गन्धर्वाः किन्नराः सिद्धा नागा विद्याधरास्तथा रमन्ते सततम् तत्र नारीभिर्भास्वरप्रभाः सर्वे सुकृतकर्माणः सर्वे रतिपरायणाः सर्वे कामार्थसहिता वसन्ति सहयोषितः गीतवादित्रनिर्घोषः सोत्कृष्टहसितस्वनः श्रूयते सततम् तत्र सर्वभूतमनोरमः तत्र नामुदितः कश्चिन्नात्र कश्चिदसत्प्रियः अहन्यहनि वर्धन्ते गुणास्तत्र मनोरमाः समतिक्रम्य तम् देशमुत्तरः पयसाम् निधिः तत्र सोमगिरिर्नाम मध्ये हेममयो महान् इन्द्रलोकगता ये च ब्रह्मलोकगताश्च ये देवास्तम् समवेक्षन्ते गिरिराजम् दिवङ्गताः स तु देशो विसूर्योऽपि तस्य भासा प्रकाशते सूर्यलक्ष्म्याभिविज्ञेयस्तपतेव विवस्वता भगवांस्तत्र विश्वात्मा शम्भुरेकादशात्मकः ब्रह्मा वसति देवेशो ब्रह्मर्षिपरिवारितः न कथञ्चन गन्तव्यम् कुरूणामुत्तरेण वः अन्येषामपि भूतानाम् नानुक्रामति वै गतिः स हि सोमगिरिर्नाम देवानामपि दुर्गमः तमालोक्य ततः क्षिप्रमुपावर्तितुमर्हथ एतावद्वानरैः शक्यम् गन्तुम् वानरपुङ्गवाः अभास्करममर्यादम् न जानीमस्ततः परम् सर्वमेतद्विचेतव्यम् यन्मया परिकीर्तितम् यदन्यदपि नोक्तम् च तत्रापि क्रियताम् मतिः ततः कृतम् दाशरथेर्महत्प्रियम् महत्प्रियम् चापि ततो मम प्रियम् कृतम् भविष्यत्यनिलानलोपमा विदेहजादर्शनजेन कर्मणा ततः कृतार्थाः सहिताः सबान्धवा मयार्चिताः सर्वगुणैर्मनोरमैः
चरिष्यथोर्वीम् प्रतिशान्तशत्रवः सह प्रिया भूतधराः प्लवङ्गमाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 43 सर्गः।